ओम अत षष्ठमोऽध्यायः धूम्रलोचनवधम् नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नेदा प्रणता स्मताम् ओम नमश्चण्डिकायै ऋषिरुवाच इत्याकर्ण्य वचो देव्या सधूतो मर्षपूरितः समाचष्टः समागम्य दैत्यराजाय विस्तरात् तस्य दूतस्य तद्वाक्यमाकर्ण्याश्रराट्टतः शक्रोदप्राह दैत्यानामधिभं धूम्रलोचनम् हे धूम्रलोचनासुत्वं स्वसैन्ये परिवारितः कामानयबलात् दुष्टां केशाकर्षणविह्वलां तत्परित्राणतः कश्चित् यदि वो तिष्ठते परः सहन्तव्यमरो वापि यक्षो गन्धर्व एव वा ऋषिरुवाच तेनाज्ञप्तस्ततः शीघ्रं स दैत्यो धूम्रलोचनः वृतषष्ट्यासहस्राणामसुराणां धृतं ययौ सा दृष्ट्वा तां ततो देवी तुगिनाचलसंस्थितां जगादोच्छैप्रिया हीति मूलं शुम्भनिशुम्भयोः न चेत् प्रीत्यात्य भवति मद्भर्तारमुपैष्यति ततो बलान्नयाम्येष केशाकर्षणविह्वलां देव्युवाच दैत्येश्वरेण प्रहितो बलवान् बलसंवृतः बलान्नयसि मामेवं ततः किं ते करोम्यहम् ऋषिरुवाच इत्युक्तः सोऽभ्यदावत्तामसुरो धूम्रलोचनः हुङ्कारेणैव तं भस्म सा चकाराम्बिका तथा अतः क्रुद्धं महासैन्यम् असुराणां तथाम्बिका ववर्षसायकैस्तीक्ष्णैस्तथा शक्तिपरस्वदैः ततो दुदशडः कोभात् कृत्वा नाथं सुभैरवम् पपादासुरसेनायां सिंहो देव्या स्ववाहनः काञ्चित्करप्रहारेण दैत्यानाश्येन चापरान् आक्रान्त्याश्चादरेणान्यान् जगानसमहासुरान् केषाञ्चित्पाटयामास न कैकोष्ठानि केसरी तथा तलप्रहारेण शिरांसि कृतवान् पृथक् विच्छिन्नभागुशिरसकृतास्तेनस्तथा परे पपौ च रुदिरं कोष्टा धन्येषां द्युतकेशरः क्षणेन तद्फलं सर्वं क्षयं नीतं महात्मना तेन केसरिणा देव्या वाहनेनातिकोपिना श्रुत्वा तमसुरं देव्या निगतं धूम्रलोचनम् बलं चक्षयितं कृष्णं देवी केतरिण ततः शुकोपदैत्याधिपतिः शुम्भप्रस्फुरिताधरः आज्ञापयामास चतौ चण्डमुण्डौ महासुरौ हे चण्ड हे मुण्डबलैर्बहुभिर्परिवारितौ तत्र गच्छत गत्वा च सा समानीयतां लघु केशाश्वाकृष्य बद्ध्वा वा यदि वः संशयो युधे ततःशेषायुधैः सर्वैरसुरैर्विनिहन्यताम् तस्यां हतायां दुष्टायां सिंहे च विनिपादिते शीघ्रमागम्यतां बद्ध्वा गृहीत्वा तामथाम्बिकाम् इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये धूम्रलोचनवधो नाम षष्ठमोऽध्यायः।